श्रिदानन्दचिन्तामणिस्त्रीनिवासं सदा सच्चिदानन्दपूर्णप्रकाशम् उदारं सुदारं सुराधारमीशं परं ज्योतिरूपं भजे भूतनाथम् विभुं वेदवेदान्तवेद्यं वरिष्ठं विभूतिप्रदं विश्रुतं ब्रह्मनिष्ठं विभासत्प्रभावप्रभं पुष्कलेष्टं परं ज्योतिरूपं भजे भूतनाथम् परित्राणदक्षं परब्रह्मसूत्रं स्फुरच्चारुगात्रं भवद्वान्तमित्रं परं प्रेमपात्रं पवित्रं विचित्रं परं ज्योतिरूपं भजे भूतनाथम् परेशं प्रभुं पूर्णकारुण्यरूपं गिरीशादिपीठोज्ज्वलच्चारुदीपं सुरेशादिसंसेवितं सुप्रतापं परं ज्योतिरूपं भजे भूतनाथम् हरीशानसंयुक्तशक्तेकवीरं किरातावतारं कृपापाङ्गपूरं किरीटावतं सोज्ज्वलत्पिज्वपारं परं ज्योतिरूपं भजे भूतनाथम् गुरुं पूर्णलावण्यपादादिकेशं गरीयं महाकोटिसूर्यप्रकाशं कराम्बोरुहन्यस्तवेत्रं सुरेशं परं ज्योतिरूपं भजे भूतनाथम् महायोगपीठे ज्वलन्तं महान्तं महावाक्यसारोपदेशं सुशान्तं महर्षिप्रहर्षप्रदं ज्ञानगन्धं परं ज्योतिरूपं भजे भूतनाथम् महारण्यमन्मानसान्तर्निवासान् अहङ्कारदुर्यारहिंस्रामृगादीन् हरन्तं किरातावतारं चरन्तं परं ज्योतिरूपं भजे भूतनाथम् पृथिव्यादिभूतप्रपञ्चातरस्थं पृथग्भूतचैतन्यजन्यप्रशस्तं प्रधानं प्रमाणं पुराणप्रसिद्धं परं ज्योतिरूपं भजे भूतनाथम् जगज्जीवनं पावनं भावनीयं जगद्व्यापकं दीपकं मोहनीयं सुखाधारमाधारभूतं तुरीयं परं ज्योतिरूपं भजे भूतनाथम् इहामुत्रसौख्यसम्पन्निदानं महाद्योनिमव्याहतात्मादिबानम् अहः पुण्डरीकाननं दीप्यमानं परं ज्योतिरूपं भजे भूतनाथम् त्रिकालस्थितं सुस्थिरं ज्ञानसंस्थं त्रिधामत्रिमूर्त्यात्मकं ब्रह्मस्वस्थं त्रयीमूर्तिमार्तिच्चिदं शक्तियुक्तं परं ज्योतिरूपं भजे भूतनाथम् इडां पिङ्गलां ससुषुम्नां विशन्तं गुडं ब्रह्मरन्ध्रस्वतन्त्रं सुशान्तं दृढं नित्यनिर्वाणमुद्भावयन्तं परं ज्योतिरूपं भजे भूतनाथम् अणुब्रह्मपर्यन्तजीवैकबिम्बं गुणाकारमत्यन्तभक्तानुकम्बम् अनर्कं शुभोर्वर्कमार्थावलम्बं परं ज्योतिरूपं भजे भूतनाथम् इति श्रीधर्मशास्ताभुजङ्गस्तोत्रं सम्पूर्णम्। ॐ स्वामिये शरणमय्यप्पा।